वाल्मीकीय रामायणम वालकांडम अथ त्रयोविंशः सर्गः। प्रभातायं तु सर्वायं विश्वामित्रो महामुनिः अभ्यभासत काकुत्स्थो शयानोपर्ण संस्तरे कौशल्या सुप्रजा राम पूर्वा संध्यां प्रवर्तते उत्तिष्ठ नर सार्दूल कर्तव्यं दैवमाह्निकं तस्यर्षेः परमोदारं वचः श्रुत्वा नरोत्तमौ स्नात्वा कृतो दको वीरो जयपतुः परमं जपं कृतान्विको महावीर्यो विश्वामित्रं तपोधनम् अभिवाद्याति संहृष्टो गमनायाभितस्थतुः। तो प्रयान्तो महावीर्यो दिव्यां त्रिपथगां नदीं दृदृशास्ते ततस्तत्र शरय्यः संगमे शुभेः तत्राश्रमपदं पुण्य मृषीणां भावितात्मनां बहुवर्षसहस्राणि तप्यतां परमं तपः। तं दृष्ट्वा परमे प्रीतो राघवो पुण्यमाश्रमम् उचतुस्तं महात्मानं विश्वामित्रमिदं वचः। कश्यायमाश्रमः पुण्यः कौतन्नस्मिन् वसते पुमान् भगवच्छ्रोतुमिच्छावः परं कौतूहलं हीनौ। तयोस्तद्वचनं श्रुत्वा प्रहृष्य मुनिपुङ्गवः अब्रवीच्छ्रूयतां राम यस्यायं पूर्व आश्रमः कन्दर्पो मूर्तिमानासीत् काम इत्युच्यते बुधेः। तपस्यन्तमिहस्थाणुं नियमेन समाहितं कृतोद्वाहं तु देवेशं गच्छन्तं समरुद्गणं धर्षयामास दुर्मेधा हंकृतश्च महात्मना। अभध्यातश्च रुद्रेण चक्षुषा रघुनन्दन व्यसीर्यन्त शरीरात् स्वात् सर्वगात्राणि दुर्मते तत्र गात्रं हतं तस्य निर्दग्धस्य महात्मनः। अशरीरः कृतः कामः क्रोधा देवेश्वरेणः अनंग इति विख्यातस्तदा प्रभृति राघव स चांग विषयः श्रीमान् यत्रांगं श मुमोचः। तस्यायमाश्रमः पुण्यस्तस्यै मे मुनयः पुरा शिष्या धर्म परावीर तेषां पापं न विद्यते इहाद्य रजनीं राम वशेम शुभदर्शन पुण्ययोः सरितो मध्ये स्वस्तरिष्यामहे वयम् अभिगच्छामहे सर्वे शुचयः पुण्यमाश्रमम् इह वासः परोऽस्माकं सुखं वत्स्यामहे निशां स्नातश्च कृतजप्याश्च हूतहव्या नरोत्तम तेषां संवदतां तत्र तपो दीर्घेन चक्षुषा विज्ञाय परमप्रीता मुनयो हर्षमागमन् अर्घ्यं पाद्यं तथा तिथ्यं निवेद्य कुशिकात्मजै राम लक्ष्मणयोः पश्चा दकुर्वन्न तिथिक्रियां सत्कारं समनुप्राप्य कथाभीरभिरञ्जयन् यथार्हमा जपन् संध्या मृषयस्ते समाहितः तत्र वासीभिरानीता मुनिभिः सुब्रतैः सह न्यवसन् सुसुखं तत्र कामाश्रमपदै तथा कथाभीरभिरामाभि रविरामो नृपात्मजो रमयामास धर्मात्मा कौशिको मुनिपुङ्गवः। इत्यर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे त्रयोविंशः सर्गः।